भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम्। कार्यशालायाः इदं चतुर्थं दिनं समेषामत्र स्वागतम्। अद्यतन कक्षां स्वीकुर्वन्ति तिलकाचार्याः। तेषां परिचयं कर्तुमिच्छामि। डॉक्टर तिलकाचार्याः इति एते वेदविज्ञानगुरुकुले सप्तानां वर्षाणाम् अध्ययनं समाप्य अत्रैव गुरुकुले बहूनि वर्षाणि छात्रान् बोधितवन्तः। पाण्डिचेरी विश्वविद्यालये धरणीधरन् आचार्याणां निकटे एव एतैः उत्सर्गापवादविषये विद्यावारिधि पदवी प्राप्ता। अष्टाध्यायी प्रवेशः एवं कारिकाकरः इत्यादि पुस्तकानां लेखकाः अपि इमे वर्तन्ते। सम्प्रति चाणक्य विश्वविद्यालये सह प्राध्यापकत्वेन कार्यं निर्वर्तयन्तः सन्ति। तान् प्रार्थये इमां कक्षां स्वीकुर्वन्तु इति। धन्यवादः। प्रथमतः अत्र मम गुरुजनाः अपि वर्तन्ते, अतः तान् सर्वान् प्रणम्य विषयं प्रस्तोतुम् इच्छामि। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः। एवञ्च त्रिषु दिनेषु विशेषेण शब्दविषये चर्चा आसीत्। एवञ्च साधुशब्दविषये चर्चा जाता। शब्दविषयिणी या चर्चा भाष्ये वर्तते, यतः शब्दानुशासनम् इत्येव भाष्यस्य आरम्भः भवति, अथ शब्दानुशासनम् इति। एवञ्च शब्दविषये या चर्चा महाभाष्ये वर्तते, सा च चर्चा अस्माभिः अवलोकिता। एवञ्च अस्मिन् पाठे अद्य विशेषः च किञ्चिदिव अर्थविषये चिन्तयामः। एवञ्च शब्दविचारः कृतः अस्ति, अतः अर्थोऽपि प्रधानः विषयः। एवञ्च अर्थविषये किञ्चिदिव चिन्तनं कुर्मः। विशेषेण वाक्यपदीयम् आश्रित्य विचारः क्रियते, किन्तु तत्र क्रमशः वाक्यपदीयस्य श्लोकान् न पाठयामि। अवगमनार्थं ये अंशाः अपेक्षिताः तानेव अत्र उपस्थापयामि। अतः किञ्चित् प्रसिद्धं कानिचन वाक्यानि स्वीकृत्य अत्र चिन्तयामः। अहं अत्र स्क्रीन् शेर् करिष्यामि। दृश्यते खलु इदानीम्? आम् आचार्य। अत्र कानिचन वाक्यानि मया अग्रे लिखितानि वर्तन्ते। तत्र भवद्भिः उत्तरं देयं, किन्तु उत्तरं अन्म्यूट् कृत्वा न वदन्तु। प्रायः सन्देशार्थं मेसेज् प्रेषयितुम् अवकाशः भवति। एवञ्च तत्र कानिचन वाक्यानि वर्तन्ते। सर्वेषु वाक्येषु अपि नरसिंह इति पदमस्ति। पञ्चवाक्यानि प्रायः वर्तन्ते, सर्वेषु वाक्येषु अपि नरसिंह इति पदमस्ति। किन्तु कस्मिन् वाक्ये नरसिंह इति पदं विष्णोः अवतारं सूचयति इति उत्तरं देयम्। एवञ्च उत्तरं तु तत्र संख्यारूपेणेव उत्तरं दातुं शक्नुवन्ति। 1 2 3 इति टैप् कुर्वन्ति चेत् अलम्। अतः अन्म्यूट् न कुर्वन्तु, केवलं तत्र मेसेज् सन्देश उट्टङ्कनार्थं अवकाशः भवति, तत्र उत्तरं प्रयच्छन्तु। अहं वाक्यानि आदौ दर्शयिष्यामि। नरसिंहः स्तम्भं विदार्य प्रत्यक्षी भवति। नरसिंहः स्तम्भं विदार्य प्रत्यक्षी भवति। एवञ्च किं करणीयं, तत्र अत्र विद्यमानं पदं विष्णोः अवतारभूतं नरसिंहं सूचयति उत न इत्येवम् उत्तरं देयम्। आदौ वाक्यानि दर्शयिष्यामि, ततः परमेव उत्तरं
वदन्तु। नरसिंहस्य पिता उमेशः द्वितीयं वाक्यं। तृतीयं नरसिंहरावं श्रुत्वा हिरण्यकशिपुः भीतः। चतुर्थं नरसिंहरावः भारतस्य प्रधानमन्त्री आसीत्। पञ्चमं नरसिंहः हिरण्याक्षस्य निहन्ता। इदानीम् उत्तरं वक्तुं शक्नुवन्ति। प्रश्नं न पृच्छन्तु, केवलम् उत्तरविषये एव। निमिषद्वयं स्वीकुर्वन्तु, चिन्ता नास्ति। एवञ्च बहुभिः उत्तरं लिखितं। कैश्चित् प्रथमवाक्ये इति उत्तरं दत्तमस्ति, कैश्चित् प्रथमे तृतीये इति उत्तरं दत्तं, कैश्चित् प्रथमे तृतीये पञ्चमे इति उक्तं, पञ्चमे केवलम् इत्यपि उत्तरमस्ति। एवञ्च प्रथमे श्लोके प्रथमवाक्ये वाक्यविषये तु कस्यापि सन्देहः नास्ति। प्रायः सर्वेपि प्रथमवाक्यं तु लिखितवन्तः। एवञ्च अस्तु, प्रश्नः कः इदानीं कथम् अस्य अर्थः? इदानीं भवद्भिः उत्तरं दत्तं, किं समीचीनं किम् असमीचीनम् अनन्तरं चिन्तयामः। किन्तु यदा मया प्रश्नः पृष्टः तदा भवद्भिः अन्तिमवाक्ये दोषः अस्ति इत्यपि केचन चिन्तयन्ति। तद्विषये चर्चां करिष्यामि। एवञ्च यदा मया प्रश्नः पृष्टः इदानीं भवन्तः उत्तरं दातुम्, अर्थात् अस्मिन् वाक्ये नरसिंहपदस्य अयमर्थः इति निर्णेतुं शक्नुवन्ति। प्रथमवाक्ये नरसिंहपदस्य अयमर्थः, द्वितीयवाक्ये अयमर्थो न, तृतीयवाक्ये अयमर्थः, अथवा पञ्चमवाक्ये कोऽपि दोषः वर्तते इति अस्माभिः निर्णयः कृतः। एवञ्च कथं ज्ञातं? यतः सर्वेषु वाक्येषु अपि नरसिंहः इत्येव पदमस्ति। इदानीं वाक्यद्वये नरसिंहराव इति पदं वाक्यद्वये अस्ति। तथापि अस्माभिः तत्र तृतीयवाक्यं चितं, चतुर्थं वाक्यं केनापि न चितम्। एवञ्च अत्र विद्यमानपदस्य कः अर्थः इति निर्णेतुं कोऽपि क्रमः अस्ति अस्माकं मनसि। तदाश्रित्य अस्माभिः निर्णयः क्रियमाणः अस्ति। अत्र नरसिंहपदस्य विष्णोः अवतारः इत्यर्थः, अत्र विष्णोः अवतारः इत्यर्थो न, एवञ्च अत्र इदं वाक्यम् अशुद्धमस्ति इति अस्माभिः निर्णयः क्रियमाणः वर्तते। एवञ्च अर्थस्य निर्णयः कथं भवति? यद्यपि सर्वेषु वाक्येषु नरसिंहपदमस्ति, तथापि वयम् एतेषु वाक्येषु समीचीनतया अर्थं निर्णेतुं समर्थाः स्मः। एवञ्च पदं समानं चेदपि, अथवा व्युत्पत्त्या व्याकरणव्युत्पत्तिं यदि पश्यन्ति, प्रायः सर्वेषु वाक्ये सर्वत्रापि नरसिंहपदस्य व्युत्पत्तिः समानरीत्या एव उच्येत। तथापि अर्थे कश्चन भेदः अस्ति इति सर्वैरपि निश्चितम्। एवञ्च अयम् अर्थभेदः अथवा अर्थः कथं निर्णीयते? अन्यदेकम् उदाहरणं स्वीकरिष्यामि, ततः परं पुनः आगमिष्यामि। अत्र एतेषां वाक्यानां विषये पुनः चर्चां करिष्यामः। अयं कश्चन प्रसिद्धः श्लोकः, वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति। अत्र पितरौ इति पदमस्ति। कः अर्थः इति यदि चिन्तयामः, अत्र द्वित्वाः प्रश्नाः भवितुमर्हन्ति। प्रथमतः विग्रहवाक्यं कथं? पितरौ इति द्विवचनं तु दृश्यते, अतः विग्रहवाक्यं कथम् इति प्रश्नो भवति। तत्र द्विधा विग्रहवाक्यं वक्तुं शक्येत। कश्चन वदेत् पिता च पितरौ, यथा रामश्च रामौ एकशेषः, एवं पिता च पितरौ।
कथं पिता च पितरौ पार्वती परमेश्वरौ इति खलु अस्ति, तस्य विशेषणं खलु इति चेत् न तत्र पार्वतीपः च रमेश्वरश्च पार्वती परमेश्वरौ इति कश्चन विग्रहवाक्यं प्रदर्शयति। पार्वतीपः शिवः, रमायाः ईश्वरः विष्णुः, द्वौ अपि तत्र द्वौ स्तः, अतः पितरौ इति द्विवचनम् इति कश्चन अर्थं वदेत्। अन्यः कश्चन वदेत् न माता च पिता च पितरौ, एकशेषः, किन्तु माता च पिता च पितरौ इति विग्रहवाक्यं दर्शनीयम्। उभयत्रापि एकशेषः एव, एकत्र माता च पिता च पितरौ इति अर्थः उच्यते, अन्यत्र पिता च पितरौ इति विग्रहवाक्यं प्रदर्शितम्। कथं माता च पितरौ, पार्वती च परमेश्वरश्च पार्वती परमेश्वरौ इति, अत्र पार्वती माता, परमेश्वरः पिता, अतः माता च पिता च इति वक्तव्यम् इति अन्यः कश्चन वदेत्। एवञ्च कथं निर्णयः क्रियते, अयमेव अर्थः अत्र स्वीकार्यः। अर्थनिर्णयः कथं भविष्यति, अथवा इतोपि चिन्तयामश्चेत् पिता इति पदस्यैव व्युत्पत्त्या कश्चन अर्थः उच्यते। पाति रक्षति इति पिता, यः रक्षति सः पिता, अथवा यः जनकः सः अपि पिता इति लोके व्यवह्रियते। एवं पूर्वजाः अपि पितरः इति व्यवह्रियन्ते। बहुत्र रघुवंशे एव तत्र तस्मिन् अर्थे पूर्वजाः इत्यस्मिन् अर्थेपि पितरः इति प्रयोगः दृश्यते। किन्तु अत्र तु कश्चन एकः अर्थः निर्णीयते, अयमेव अर्थः इति निर्णयः कथं क्रियते? यदा बहवः अर्थाः भवितुम् अर्हन्ति, व्युत्पत्त्या कश्चन अर्थः प्राप्यते, रूढः अर्थः कश्चन भवति, एवञ्च अयमेव अर्थः इति कथं निर्णीयते, इदमेव विग्रहवाक्यम् इति कथं निर्णीयते इति सामान्यतः प्रश्नः भवितुम् अर्हति। तदर्थं तत्र कश्चन मार्गोपायः वाक्यपदीये प्रदर्श्यते। आदौ तत्र किमस्ति इति विचिन्त्य ततः परं पुनः एतेषां विषये चिन्तयिष्यामः। अयं कश्चन श्लोकः वाक्यपदीये वर्तते। इदानीं यत् मया दर्शितं तत्सर्वं तत्र पदान्येव दर्शितानि। पदस्य अर्थः कथं निर्णीयते इति प्रश्नः आसीत्, अतः पदान्येव मया प्रदर्शितानि। तत्र कथं किं चिन्त्यते वाक्यपदीये इति चेत्, पृथक् निविष्टतत्त्वानां पृथगर्थानुपातिनाम् इन्द्रियाणां यथा कार्यं ऋते देहात् न कल्पते, तथा पदानां सर्वेषां पृथगर्थनिवेशिनां वाक्येभ्यः प्रविभक्तानाम् अर्थवत्ता न विद्यते। तत्र प्रथमश्लोके उदाहरणत्वेन उदाहरणं दत्तं, उदाहरणं प्रदर्शितम्। इन्द्रियाणि वर्तन्ते, निविष्टतत्त्वानां इन्द्रियाणां यथा कार्यं देहात् ऋते न कल्पते। यद्यपि सर्वेषामपि इन्द्रियाणां किञ्चित् कार्यमस्ति, हस्तस्य कार्यमन्यत्, हस्तयोः कार्यमन्यत्, पादयोः कार्यमन्यत्, नेत्रेन्द्रियस्य कार्यमन्यत्, श्रोत्रेन्द्रियस्य कार्यमन्यत्, एवं सर्वेषामपि इन्द्रियाणां कार्यं भिन्नं चेदपि कदा तानि सर्वाणि कार्यं कर्तुं क्षमन्ते इति चेत् देहः अपेक्षितः। यदि शरीरमस्ति तर्हि श्रोत्रेन्द्रियं शब्दं गृह्णाति, एवं पद्भ्यां चलनं शक्यते। इन्द्रियाणां कार्यं, यद्यपि सर्वेषाम् अपि इन्द्रियाणां किञ्चित् कार्यं वर्तते, तथापि तत्सर्वं कर्तुं शरीरम् अपेक्षितं। शरीरेण विना इन्द्रियाणां कार्यं भवितुं नार्हति। इन्द्रियाणां यथा कार्यं ऋते देहात् न कल्पते। शरीरेण विना केवलं पादौ वर्तेते चेत् किमपि न भवति, अतः ऋते देहात् न कल्पते। एवं पदानां सर्वेषां पृथगर्थनिवेशिनां, सर्वेषामपि पदानाम् अर्थाः सन्ति, विभिन्नाः अर्थाः अपि दृश्यन्ते, तथापि वाक्येभ्यः प्रविभक्तानाम् अर्थवत्ता न विद्यते। कथं शब्दानाम् अर्थः अथवा पदानाम् अर्थः
ज्ञायते पदानाम् अर्थनिर्णयार्थं वाक्यम् अपेक्षितम्। यदि वाक्यं किञ्चित् नास्ति तर्हि यद्यपि सर्वेषां पदानां कश्चन अर्थः भवितुम् अर्हति तथापि तेषाम् अर्थवत्ता कः अर्थः इति निर्णेतुं न शक्यते। वाक्येभ्यः प्रविभक्तानाम् अर्थवत्ता न विद्यते। वाक्यं कदा कल्पनीयं भवति। यदि वाक्यं न कल्पितं पदान्येव वर्तन्ते तर्हि तेषाम् अर्थः निर्णेतुं न शक्यते। किञ्चित् उदाहरणं दर्शयिष्यामि। एवञ्च इन्द्रियाणां यथा कार्यं ऋते देहान्न कल्पते तथा सर्वेषां पदानां पृथक् अर्थनिवेशिनां सर्वेषामपि कश्चन अर्थः अस्ति चेदपि वाक्येभ्यः प्रविभक्तानां यदि वाक्यमिति किञ्चित् नास्ति तर्हि अर्थवत्ता न विद्यते। पदानां कोऽपि अर्थो नास्ति वस्तुतः। उदाहरणं किञ्चित् स्वीकुर्मः। इदानीं किञ्चित् अत्र त्रीणि पदानि वर्तन्ते। गौः, अश्वः, गजः इति उक्तं। कः अर्थः? सर्वेषां कश्चन अर्थस्तु अस्ति एव। गौः इति पदस्यापि कश्चन अर्थः अस्ति, अश्वः इत्यस्यापि अस्ति, गजः इत्यस्यापि अस्ति। किन्तु एवं पदानाम् उच्चारणेन किमपि न ज्ञायते। इतोपि बहूनि पदानि पठितुं शक्यन्ते, तावता किमपि न ज्ञायते। कदा अस्य अर्थवत्ता सिद्ध्यति? किमपि वाक्यं कल्पनीयं भवति। उदाहरणार्थं मया किञ्चित् वाक्यं कल्पितं। गौः, अश्वः, गजः इत्येते वर्तन्ते इति यदा वाक्यं कल्पितं तदा कश्चन अर्थः अस्ति। गजः इति अस्ति, सः क्वचित् प्रदेशे अस्ति इति किमपि तद्विषये वक्तुं शक्यते। यदि वाक्यं किञ्चित् नास्ति, वाक्यं किं भवति? एकतिङ् वाक्यम् इति सामान्यतः उच्यते। तिङन्तं किञ्चित् अपेक्षितं, तिङन्तघटितं वाक्यं भवति। एवञ्च तिङन्तपदं यदि नास्ति तर्हि यद्यपि पदानां कश्चन अर्थः वर्तते तथापि तस्य अर्थवत्ता नास्ति एव। यतः किमपि प्रयोजनं नास्ति, किमपि न ज्ञायते तेन। केवलं गौः, अश्वः, गजः एवं बहूनि पदानि पठ्यन्ते चेदपि किमपि न ज्ञायते। कदा किञ्चित् ज्ञानम् उदेति? यदा किञ्चित् वाक्यं क्रियते, किञ्चित् तिङन्तपदं तत्र योज्यते, तदा कश्चन अर्थः तत्र प्राप्यते। गौः, अश्वः, गजः इत्येते वर्तन्ते। अथवा तत्र यदि किमपि न उक्तं, तत्र दोषः अपि अस्ति, गैः इति जातं गौः। यदि गौः इति उक्तं सामान्यतः किं क्रियते? अतः एव क्रियापदम् अध्याह्रियते। गौः इत्यस्य गौः अस्ति इत्यर्थः। लोकेष्वपि एवमेव क्रियते। यदि किञ्चित् क्रियापदं नास्ति तर्हि क्रियापदम् अध्याहृत्य अन्वयः क्रियते। अन्यथा यदि क्रियापदं नास्ति तर्हि तत्र अर्थस्य निर्णयः न भवति। अर्थात् किञ्चित् वाक्यम् अपेक्षितं। वाक्यस्तरे एव अर्थः वस्तुतः निर्णीयते। अतः एव इदानीं तत्र प्रसिद्धम् उदाहरणम् अस्ति। द्वारम् इति उक्तं चेत् कश्चन अन्तः प्रविष्टः द्वारम् उद्घाट्य द्वारम् इत्युक्तं। यद्यपि अत्र वाक्यं नास्ति, एकमेव पदं प्रयुक्तं, किन्तु वाक्यं कल्प्यते। किञ्चित् द्वारं पिधेहि इति वाक्यं परिकल्प्य अस्य अर्थः कः इति निर्णीयते। एवम् अतः सर्वेषां पदानां पृथगर्थनिवेशिनां वाक्येभ्यः प्रविभक्तानाम् अर्थवत्ता न विद्यते। अतः अर्थनिर्णयार्थं प्रथमतः वाक्यं किञ्चित् अपेक्षितं। तदा एव पदानाम् अर्थः निर्णेतुं शक्यते। न केवलं तत्र अर्थविशेषः, यदा बहवः अर्थाः भवन्ति, यथा पूर्वम् अस्माभिः उदाहरणानि दृष्टानि, तत्रापि कथम् अर्थः निर्णीयते? वाक्यमाश्रित्य एव अर्थः निर्णीयते। उदाहरणार्थं गजः अस्ति इति उक्तं चेत् अतः गजः इति पदस्य कः अर्थः? कथं ज्ञायते? प्रायः गजः अस्ति इति उक्तं मया, अतः गजः नाम कश्चन प्राणिविशेषः इति अस्माभिः निर्णीयते। सः अस्ति इति अर्थः अस्य वाक्यस्य स्यात्। इतोपि वाक्यं दीर्घमस्ति चेत् तदा इतोपि स्पष्टतया किम् इति वक्तुं शक्यते। एतावदेव यदि पदद्वयमेव अस्ति तदा किं वक्तुं शक्यते? गजः इति कश्चन अस्ति, कश्चन प्राणिविशेषः, सः वर्तते इति एतावान् अर्थः निर्णीयते।
अथवा अगजा गणेशस्य माता इति उक्तं चेत् अत्रापि गज इति पदमस्ति, किन्तु अत्र तु कश्चन अन्यः अर्थः उच्यते। कथम् अन्यः अर्थः उच्यते? गणेशस्य माता इति पदमस्ति अत्र। एवञ्च अन्यानि पदानि वर्तन्ते इति कारणेन अगजा इति पदस्य गजः प्राणिविशेषसम्बद्धतया अर्थः न क्रियते, किन्तु अगः नाम पर्वतः, अगात् जायते इति अगजा च पार्वती, पर्वतस्य अपत्यं स्त्री इत्यर्थे अगजा इति पदम् इति। अत्र अन्यानि पदानि वर्तन्ते इति कारणेन तदाश्रित्य अगजा इति पदस्य कः अर्थः इति निर्णयः क्रियते। यदि वाक्यं किमपि नास्ति तर्हि अर्थस्य निर्णयेपि क्लेशः भवति। एवमेव गजः इति वदति इति उक्तं चेत् इदानीं गजः इत्यस्य अन्यः अर्थः, गजः इति वदति कः अर्थः? गजपदम् उच्चारयति इत्यर्थः। ग अ ज अ एतान् वर्णान् उच्चारयति। कथमयम् अर्थः इति ज्ञातम्? इति पदमस्ति। यदा इति पदं योज्यते तदा तत्र आनुपूर्वी एव अर्थः भवति। एवञ्च गजः अस्ति इत्यत्र गजपदस्य अर्थः अन्यः, गजः इति वदति इत्यत्र गजपदस्य अर्थः अन्यः। अयम् अर्थभेदः कथं निर्णीतः इति चेत् तत्र वाक्यमाश्रित्य वाक्ये विद्यमानानि पदानि दृष्ट्वा अस्मिन् वाक्ये अस्य पदस्य अयम् अर्थः इति निर्णयः क्रियते। एवञ्च अतः वाक्यमाश्रित्य पदस्य पदार्थः निर्णीयते। वाक्ये किं भवति? वाक्ये बहूनि पदानि भवन्ति। एवञ्च अन्येन पदेन सह सम्बन्धः कीदृशः वर्तते अस्य पदस्य इति आश्रित्य कः अर्थः इति निर्णेतुं शक्यते। अतः एव तत्र वाक्यपदीये बहवः अंशाः चर्च्यन्ते। कथं तत्र अर्थः यदा एकस्य पदस्य बहवः अर्थाः भवन्ति, कथं विशेषार्थः अयमेव अर्थः इति निर्णयः कथं क्रियते इति विषये तत्र केचन अंशाः वाक्यपदीये चर्च्यन्ते। तान् अंशान् प्रदर्शयिष्यामि। अयं श्लोकः दृश्यते। संसर्गो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिङ्गं शब्दस्यान्यस्य सन्निधिः सामर्थ्यम् औचिति देशः कालः व्यक्तिः स्वरादयः शब्दार्थस्य अनवच्छेदे विशेष स्मृतिहेतवः इति अत्र बहवः अंशाः उक्ताः। कथम् अस्य शब्दस्य अयमेव अर्थः इति निर्णयः कथं क्रियते इति एतैः अंशैः अस्माभिः निर्णीयते अस्य पदस्य अयमेव अर्थः इति। एवञ्च अत्र बहवः अंशाः सन्ति। संसर्गः, विप्रयोगः, साहचर्यं, विरोधिता, अर्थः, प्रकरणं, लिङ्गं, शब्दस्य अन्यस्य सन्निधिः, सामर्थ्यम्, औचिति, देशः, कालः, व्यक्तिः, स्वर आदयः। एवञ्च इतोपि अन्ये अंशाः भवितुमर्हन्ति, एतावन्तः एव इत्यपि न। अतः एव आदयः इति उक्तम्। एतान् सर्वान् अंशान् आश्रित्य कस्मिंश्चित् वाक्ये कस्यचित् पदस्य अयमर्थः इति निर्णयः क्रियते। एकैकस्य उदाहरणानि पश्यामः। संसर्गः, संसर्गो नाम कः? सम्बन्धः। सकिशोरा धेनुः आनीयताम् इति मया वाक्यं प्रयुक्तम्। किशोरपदस्य अर्थद्वयमस्ति। बालकः इत्यपि अर्थः भवितुमर्हति, गोवत्सः इत्यपि अर्थः भवितुमर्हति। अत्र अयमेव अर्थः इति कथं निर्णीयते? धेनुः इति पदमस्ति। एवञ्च धेनुपदसंसर्ग, धेनुपदेन सम्बन्धः वर्तते इति कारणेन अत्र किशोरपदस्य गोवत्सः इति अर्थः निर्णीयते। बालकः इति यदि अर्थः स्वीक्रियते तर्हि प्रायः कदाचित् सम्भवेत्, सामान्यतः सः अर्थः न युज्येत। कदाचित् यदि अर्थः कदाचित् बालकः इत्येव अर्थः युज्येत, किन्तु तदा
अयमेव अर्थः